ॐ भुवः सन्न्यस्तं मया ॐ स्वः सन्न्यस्तं मया ॐ भूर्भुवस्वः सन्न्यस्तं मया ॐ भूः सन्न्यस्तं मया ॐ भुवः सन्न्यस्तं मया ॐ स्वः सन्न्यस्तं मया ॐ भूर्भुवस्वः सन्न्यस्तं मया ॐ भूः सन्न्यस्तं मया ॐ भुवः सन्न्यस्तं मया ॐ स्वः सन्न्यस्तं मया ॐ भूर्भुवस्वः सन्न्यस्तं मया ॐ भूः सन्न्यस्तं मया ॐ भुवः सन्न्यस्तं मया ॐ स्वः सन्न्यस्तं मया ॐ भूर्भुवस्वः सन्न्यस्तं मया ॐ भूः सन्न्यस्तं मया ॐ भुवः सन्न्यस्तं मया ॐ भूर्भुवस्वः सन्न्यस्तं मया ॐ भूः सन्न्यस्तं मया ॐ भुवः सन्न्यस्तं मया ॐ स्वः सन्न्यस्तं मया ॐ भूर्भुवस्वः सन्न्यस्तं मया ॐ भूः सन्न्यस्तं मया ॐ भुवः सन्न्यस्तं मया ॐ स्वः सन्न्यस्तं मया ॐ भूर्भुवस्वः सन्न्यस्तं मया ॐ भूः सन्न्यस्तं मया ॐ भुवः सन्न्यस्तं मया ॐ स्वः सन्न्यस्तं मया ॐ भूर्भुवस्वः सन्न्यस्तं मया ॐ